ॐ श्रीलक्ष्मीदेव्यै नमः श्रीमहालक्ष्मी अष्टकम् ॐ नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मीर्नमोऽस्तु ते नमस्ते, महा महा नमस्ते गरुडारूढे डोलासुरभयङ्करे सर्वपापहरे देवि महालक्ष्मी नमोस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवि महालक्ष्मी नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तु ते आद्यन्तरहिते देवि आदिशक्तिमहेश्वरी योगग्ने योगसम्भूते महालक्ष्मी नमोऽस्तु ते स्थूलसूक्ष्मे महारौद्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मी नमोस्तु ते पद्मासनस्थिते दे देवि परब्रह्मस्वरूपिणि परमेशी जगन्मातः महालक्ष्मी नमोऽस्तु ते श्वेताम्बरदरे देवि नानालङ्कारभूषिते जगत्तिते जगन्मातः महालक्ष्मी नमोऽस्तु ते महालक्ष्म्याष्टकं स्तोत्रं यः पटेद्भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पटे नित्यं महापापविनाशनं द्विकालं यः पटे नित्यम् धनधान्यसमन्वितः त्रिकालं यः पटेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्नावरदाशुभा इतीन्द्रीकृतमहालक्ष्म्याष्टकस्तवं सम्पूर्णम्